नमस्सर्वेभ्यः सुस्सायं च। अद्य स्त्रीप्रत्ययप्रकरणं पठामः। स्त्रीप्रत्ययसूत्राणाम् अधिकारसूत्रं वर्तते स्त्रियाम् इति एकपदं सूत्रं। समर्थानां प्रथमाद्वा इति सूत्रपर्यन्तं स्त्रियाम् इति सूत्रस्य अधिकारः वर्तते। आकारान्तस्त्रीलिङ्गशब्देषु स्त्रीप्रत्ययाः भवन्ति टाप्, डाप्, चाप् इत्यादयः। ईकारान्तस्त्रीलिङ्गशब्देषु स्त्रीप्रत्ययाः भवन्ति ङीप्, ङीष्, ङीन् इत्यादयः। एतेषां प्रत्ययानां प्रयोगः कथं भवति इति पश्यामः। अजाद्यतष्टाप् इति सूत्रम्। अजाद्यतः टाप् इति द्विपदं सूत्रम्। अजादीनाम् अकारान्तस्य च वाच्यं यत् स्त्रीत्वं तत्र द्योत्ये टाप् स्यात् इति सूत्रार्थः। अत्र अजादिगणपठितशब्दाः सन्ति अज, अश्व, एडक, मूषिक प्रभृतयः। एतैः सह टाप् प्रत्ययोगे अजा, एडका, अश्वा, चटका, मूषिका चेति स्त्रीलिङ्गरूपं भवति। अकारान्तपुल्लिङ्गशब्दैः सह टाप् प्रत्ययः भवति चेत् स्त्रीलिङ्गरूपं भवति। यथा बाला, वत्सा, होडा, मन्दा, विलाता इत्यादयः। स्मुभस्त्राजिनशनपिण्डेभ्यः फलात् इति वार्तिकेन टाप् प्रत्यये सम्भस्त्राजिनशनपिण्डेभ्यः फलात् इति वार्तिकेन टाप् प्रत्यये संफला, भस्त्रफला इत्यादीनि रूपाणि भवन्ति। सदच् काण्डप्रान्तशतैकेभ्यः पुष्पात् इति वार्तिकेन टाप् प्रत्यये सत्पुष्पा, प्राक्पुष्पा, प्रत्यक्पुष्पा इत्यादीनि रूपाणि भवन्ति। मूलान्नञः इति वार्तिकम्। मूलात् नञः इति द्विपदं वार्तिकम्। नञ्पूर्वकमूलशब्दात् स्त्रीत्वविवक्षायां टाप् प्रत्ययः भवति इत्यर्थः। एवम् अमूला इति रूपं भवति। उगितश्च इति सूत्रम्। उगितः च इति द्विपदं सूत्रम्। उगिदन्तात् प्रातिपदिका स्त्रियां ङीप् स्यात् इति सूत्रार्थः। उगिदन्तः इत्युक्ते उक् अन्ते यस्य सः उगिदन्तः। उक् नाम अयुनृक् इत्यत्र उ ऋ इल् चेति उक्। एवम् उगिदन्तशब्दाः इत्यस्य मतुप्, इयसुन्, कृतवतु शत्रुप्रत्ययान्तशब्दाः इत्यर्थः भवति। एतैः सह स्त्रीलिङ्गे ङीप् प्रत्ययः भवति। यथा भवन्ति, पचन्ति, दीव्यन्ति, धनवती, बुद्धिमती, पतिमती, पद्मवती, गतवती, पीतवती, प्राची, प्रतीची इत्यादीनि रूपाणि। वनोरच इति सूत्रेण ङीप् प्रत्यये अतिसुत्वरी, अतिधीवरी, शर्वरी इत्यादीनि रूपाणि भवन्ति। बहुव्रीहौ वा इति वार्तिकेन विकल्पेन ङीप् प्रत्यये बहुधीवरी इति रूपम्। विकल्प अभावे डाप् प्रत्यये बहुधीवा इति रूपम्। पादोऽन्यतरस्याम् इति सूत्रेण द्वौ पादौ यस्याः इत्यर्थे विकल्पेन ङीप् प्रत्यये द्विपदी इति रूपं भवति। ङीप् प्रत्यय अभावपक्षे
द्विपात् इति रूपं भवति। टाबृचि इति सूत्रम्। टाप् ऋचि इति द्विपदं सूत्रम्। ऋचि वाच्यायां पदान्तात् टाप् स्यात् इति सूत्रार्थः। यथा द्विपदारिक्, एकपदारिक् इत्यादयः। मनः इति सूत्रेण मन्नन्तात् स्त्रीलिङ्गे ङी प्रत्ययः न भवति। एवमेव अनो बहुव्रीहेः इति सूत्रेण अन्नन्तात् बहुव्रीहेः स्त्रीलिङ्गे ङीप् प्रत्ययः न भवति। डाबुभाभ्यामन्यतरस्याम् इति सूत्रम्। डाब् उभाभ्याम् अन्यतरस्याम् इति त्रिपदं सूत्रम्। सूत्रद्वयोपात्ताभ्याम् अर्थात् मन्नन्तप्रातिपदिकात् अन्नन्तबहुव्रीहेः च विकल्पेन डाप् प्रत्ययः भवति। यथा सीमा, दामा, बहुयज्वा इत्यादीनि रूपाणि भवन्ति। अत्र सीमा, दामा मन्नन्ताः, बहुयज्वा अन्नन्तबहुव्रीहि समासरूपम्। अन उबधालोपिनोऽन्यतरस्याम् इति सूत्रम्। अनः उबधालोपिनः अन्यतरस्याम् इति त्रिपदं सूत्रम्। अन्नन्तात् बहुव्रीहेः उबधालोपिनः वा ङीप् स्यात् इति सूत्रार्थः। बहुराज्ञी इति रूपम्। ङीप् प्रत्ययाभावपक्षे डाप् प्रत्यये बहुराजा इति रूपं भवति। अनुपसर्जनात् इति एकपदम् अधिकारसूत्रं भवति। यूनस्ति इति सूत्रपर्यन्तम् अनुपसर्जनात् इति सूत्रस्य अधिकारः वर्तते। तिड्ढाणञ्, द्वयसज्, दध्नञ्, मात्रच्, तयप्, ठक्, ढञ्, कञ्, क्वरपः इति सूत्रेण ङीप् प्रत्यये कुरुचरी, नदी, सौपर्णेयी, ऐन्द्री, औत्सी, ऊरुद्वयसी, ऊरुदध्नी, ऊरुमात्री, पञ्चतयी, आक्षिकी, लावणिकी, यादृशी, इत्वरी इत्यादीनि रूपाणि भवन्ति। नञ्, नञीकख्युंस्तरुणतलुनानाम् उपसङ्ख्यानम् इति वार्तिकेन ङीप् प्रत्यये स्त्रैणी, पौंस्नी, शाक्तीकी, आड्यङ्करणी, तरुणी, तलुनी इत्यादीनि रूपाणि भवन्ति। वयसि प्रथमे इति सूत्रेण ङीप् प्रत्यये कुमारी इति रूपं भवति। वयस्य चरम इति वाच्यम् इति वार्तिकेन ङीप् प्रत्यये वधूटी, चिरन्टी इत्यादीनि रूपाणि भवन्ति। द्विगोः इति सूत्रेण ङीप् प्रत्यये त्रिलोकी इति रूपं भवति। पुरुषात् प्रमाणेन्यतरस्याम् इति सूत्रेण द्वौ पुरुषौ प्रमाणमस्याः इत्यर्थे विकल्पेन ङीप् प्रत्यये द्विपुरुषी इति रूपं भवति। ङीप् प्रत्ययाभावे टाप् प्रत्यये द्विपुरुषा इति रूपं च भवति। बहुव्रीहेरूधसो ङीष् इति सूत्रेण ङीष् प्रत्यये कुण्डोध्नी इति रूपं भवति। संख्याव्ययादे ङीप्
इति सूत्रेण नीप् प्रत्यये द्यूध्नि अत्यूध्नि इत्यादीनि रूपाणि भवन्ति। अत्र नीष् प्रत्ययस्य अपवादसूत्रं वर्तते संख्याव्ययादेर् इति सूत्रम्। इतोपि बहूनि उदाहरणानि सन्ति, तानि स्वयमेव अधिगन्तव्यानि। धन्यवादाः।